पुण्यावाचनम् अद पुण्याः पंचवरान् सोत्र्याभिनाय पूजयित्वा ओम पुण्याहं दीर्घमायुरस्तु शिवापस्सनन्तु सौमन्यस्सुमस्तु अक्षितं चारिष्टां चस्तु अहम् अभिवृद्धिरस्तु ओम गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरिकं सर्वभूतानां तामिहोक्वये श्रियं गन्धां पान्तु अच्युत प्रियमेधा सोच्चातारच्चत पुत्रकाः वोतपरन्नज्जस्ततारच्च पात्रच्च अक्षता पान्तु आयनेते परायणे दुर्वारोहन्तु पुष्पिनीः आद्राक्ष पुण्डरीकारिणे समुद्रस्य गृहे मे पुष्पाणि पान्तु धारामस्तु सरस्यत पूरितेषु अभोग्रहस्तु ओम गृहिणो दत्तां सुगिरं सुशर्मः ओम यदा शिवापस्सनन्तो शुभं शुभातां मदः पोदातमः पुण्याः पुण्यतमः मेधा मेध्यातमः अमृता अमृतरसाः पुत्राः ब्रह्म पवित्रेण पुत्रार्वस्मिभिः ओम गंगादि सर्वतीर्थजलामावाहयामि ओम सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णोपादोद्भवं शुद्धं सर्वमंगलदायिनं ब्रह्मणा संप्रदं यच्चपो मंत्रपूतं शुभावहं कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी विख्याताः पंचगंगाः प्रकीर्तिताः गंगादि सर्वतीर्थ जलेभ्यो नमः गंध पुष्पाक्षतां समर्पयामि वाणी हिरण्यगर्भाभ्यां नमः शुचि पुरंदराभ्यां नमः अरुंधति वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाभागवतेभ्यो नमः ओम हिरण्मयी ओम श्री प्रजापति प्रियताम्